स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः प्रातरग्निं प्रातरिन्द्रगुं हवामहे प्रातर्मित्रा वरुणा प्रातरश्विना पोषणं ब्रह्मणस्पतिं प्रातः सोममुत रुद्रगुं हुवेम प्रातरुचितं भगमुग्रगुं हुवेम वयं पुत्रमदिते यो विधर्ता आध्रश्चिद्यं मन्यमानस्तुरश्चिद्राजा चिद्यं भगं भक्षेत्याह भगप्रणेतर्भगसत्यराधो भगेमान् धियमुद वददन्नः भगप्रणो जनयगोभिरश्वै भगप्रणभृण्रुवन्तः स्याम उतेदानीं भगवन्तः स्यामोत प्रपित्व उत मध्ये अह्ना उतोदितामघवन् सूर्यस्य वयं देवानागं सुमतो स्याम भग एव भगवागुमस्तु देवास्तेन वयं भगवन्तः स्याम तन्त्वा भग सर्व इज्जो हवेमि स नो भगपुर एता भवेह समध्वरा योषसो नमन्तदधिक्रावे वशुचये पदाया वाचेनं भगन्नारथमिवाश्वावाजिन आवहन्तो अश्वावतीर्गोमतीर्न उषासो वीरवती सदमुच्छन्तु भद्राः हृतन्दुहाना विश्वतः प्रपीना यूयं पात स्वस्तिभिः सदा नः योमाग्ने भागिनगुं सन्तमथा भागं च कीर्षति भागमग्ने तङ्कुरु मामग्ने भागिनं कुरु ॐ शान्ति शान्ति शान्तिः ॐ शान्ति शान्ति शान्तिः दधिक्रावण्णो अकारिशं जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत्प्रण आयोगं शितारिषत् आपोहिष्ठामयो भुवस्थान ऊर्जे दधातना महेरणाय चक्षसे यो वशिवतमोरसस्तस्य भाजयते हनः शतीरिव मातरः तस्मा अरङ्घमामवो यस्य क्षयाय जिन्मथा आपो जनयता च नः हिरण्यवर्णाशुजयः पावकाया सुजातः कश्यपो यास्विन्द्रः अग्नेया गर्भं दधे विरूपास्तान आपश्यज्ञस्यो न भवन्तो यागं राजा वर्णो याति मध्ये सत्यान् ऋते अवपश्यन् जनानाम् मधुश्चतश्चयो याः पावकास्तान आपश्यज्ञस्यो न भवन्तो यासान् देवादिविकृण्वन्ति भक्षय्या अन्तरिक्षे बहुधा भवन्ति याः पृथिवीं पयसोन्नन्ति शुक्रास्तान आपश्यज्ञस्यो न भवन्तो शिवेन मा चक्षुषा पश्यता पश्यवया तन्वो प्रस्पृशतत्वचं मे सर्वागम् अग्निगुम् रप्सुषतो हुवे गोमयि वर्जो बलमोजो निधत्ता पवमानः सुवर्जनः पवित्रेण विचर्षणिः यः पोता स पुनातु मा पुनन्तु मा देव जनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीव्यते अग्ने क्रत्वा क्रतो गुम्रनो यत्ते पवित्रमर्चिषि अग्ने विततमन्धर ब्रह्मतेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण समेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनते देव्याघात् यस्यै बह्वीस्तनवो वीतपृष्ठा तया मदन्तः सदमाद्येषो वयज्ञस्यामपतयोरयेण वैश्वानरो रश्मिभिर्मा पुनातो
वातः प्राणे मे शिरोमयो भूः द्यावा पृथिवी पयसा पयोभिः ऋतावरी यज्ञिये मा पुनीतान् बृहद्भिः सवितस्त्रुभिः वैशिष्ट्यैर्देवमन्मभिः अग्ने रक्षैः पुनाहिमा येन देवा अपुनता येनापो दिव्यङ्गशः तेन दिव्येन ब्रह्मणा इदम् ब्रह्म पुनीमहे यः पावमानीरध्येते ऋषिभिः संहृतम् रसम् तस्मै सरस्वती दुहे क्षीरकम् सर्पेण नोदकम् पावमानी स्वस्त्ययनीः सुदुघा हि पयस्वतीः ऋषिभिः संहृतो रसः पावमानीर्दिशन्तु नः इमम् लोकमतो अमुम् कामान् समर्दयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्त्ययनीः सुदुघा हि घृतश्च्युतः ऋषिभिः संहृतो रसः ब्राह्मणेष्वनृतकम् हितम् येन देवाः पवित्रेण आत्मानम् पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यम् पवित्रम् शतोद्यामकम् हिरण्मयम् तेन ब्रह्म